श्रीवाराहीदेव्यै नमः। वाराही द्वादशनामस्तोत्रम्। वाराही द्वादशनामावली। ॐ पञ्चम्यै नमः। ॐ दण्डनादायै नमः। ॐ सङ्केतायै नमः। ॐ समयेश्वर्यै नमः। ॐ समयसङ्केतायै नमः। ॐ वाराह्यै नमः। ॐ पोत्रिण्यै नमः। ॐ शिवायै नमः। ॐ वार्तल्यै नमः। ॐ महासेनायै नमः। ॐ आज्ञाचक्रेश्वर्यै नमः। ॐ अर्घिन्यै नमः। ॐ आरिज्ञै नमः। श्री वाराही देवी द्वादशनामावली। ॐ पञ्चम्यै नमः। ॐ दण्डनादायै नमः। ॐ सङ्केतायै नमः। ॐ समयेश्वर्यै नमः। ॐ समयसङ्केतायै नमः। ॐ वाराह्यै नमः। ॐ पोत्रिण्यै नमः। ॐ शिवायै नमः। ॐ वार्तल्यै नमः। ॐ महासेनायै नमः। ॐ आज्ञाचक्राश्वर्यै नमः। ॐ आरिज्ञै नमः। శ్రీ వారాహి దేవి ద్వాదశనామాలు. ఓం పంచమ్యై నమః. ఓం దండనాదాయై నమః. ఓం సంకేతాయై నమః. ఓం సమయేశ్వర్యై నమః. ఓం సమయసంకేతాయై నమః. ఓం వారాహ్యై నమః. ఓం పుత్రిణ్యై నమః. ఓం శివాయై నమః. ఓం వార్తల్యై నమః. ఓం మహాసేనాయై నమః. ఓం ఆజ్ఞాచక్రేశ్వర్యై నమః. ఓం ఆరిజ్ఞై నమః.